नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं यद्वोत्तिष्ठ परन्तप अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजा